These 39 shlokas form Kavya Sankshepaha, which means the essence of the epic. This is the third sarga in the Balakanda or the childhood section of the original Valmiki Ramayanam in Sanskrit. Here, shlokas 1 to 6 describe Valmiki's meditation after hearing Narada's account, where he gains a deeper understanding of Rama's story through divine insight. From shloka 7 to 15, Valmiki begins to compose the Ramayanam, following the narrative as told by Narada. He recounts the events of Rama's birth, virtues, and journey with Vishwamitra, leading up to his marriage with Sita. Shlokas 16 to 27 summarize key episodes, including Rama's exile, Sita's abduction, the alliances with Sugriva and Hanuman, and the battle against Ravana in Lanka. Shlokas 28 to 39 conclude the story with Rama's victorious return to Ayodhya, his coronation, and the continuation of his reign, emphasizing the epic's timeless nature as Valmiki sets it down in poetic form. Before going into the chant, if you wish to support our efforts at the Sanskrit channel, please consider making one-time contributions or taking up monthly memberships which come with exclusive benefits. If you have the skill, time and commitment, you can also join our team to work with us on our projects. Please check the links to all of this in the description and in the pinned comment. Make sure that you like this video, subscribe to our channel, and share this widely with everyone. Thank you so much for your support. Let us now chant Valmiki Ramayanam. अथ श्रीमद्वाल्मीकीय रामायणे बालकाण्डे काव्यसङ्क्षेपः नाम तृतीयः सर्गः। श्रुत्वा वस्तु समग्रं तद्धर्मार्थसहितं हितं व्यक्तमन्वेषते भूयो यद्वृत्तं तस्य धीमतः। उपस्पृश्योदकं सम्यग् मुनिस्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणान्वेषते गतिम्। रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण स राष्ट्रेण यत्प्राप्तं तत्र तत्त्वतः। हसितं भाषितं चैव गतिर्यावच्च चेष्टितं तत्सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति। स्त्रीतृतीयेन च तथा यत्प्राप्तं चरता वने सत्यसन्धेन रामेण तत्सर्वं चान्ववैक्षत। ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः। पुरा यत्तत्र निर्वृत्तं पाणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण समहामतिः। अभिरामस्य रामस्य तत्सर्वं कर्तुमुद्यतः। कामार्थगुणसंयुक्तं धर्मार्थगुणविस्तरं समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरं। स यथा कथितं पूर्वं नारदेन महात्मना रघुवंशस्य चरितं चकार भगवान् मुनिः। जन्म रामस्य सुमहद्वीर्यं सर्वानुकूलतां लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलतां। नानाचित्राः कथाश्चान्या विश्वामित्रसहायने जानक्याश्च विवाहञ्च धनुषश्च विभेदनं राम राम विवादञ्च गुणान् दाशरथेस्तथा।
तथाभिषेकं रामस्य कैकेय्या दुष्टभावतां विघातञ्चाभिषेकस्य रामस्य च विवासनं राज्ञः शोकं विलापञ्च परलोकस्य चाश्रयम् प्रकृतीनां विषादञ्च प्रकृतीनां विसर्जनं निषादाधिपसंवादं सूतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनं भरद्वाजाभ्यनुज्ञानाच्चित्रकूटस्य दर्शनं वास्तुकर्मनिवेशञ्च भरतागमनं तथा प्रसादनञ्च रामस्य पितुश्च सलिलक्रियां पादुकाग्र्याभिषेकञ्च नन्दिग्रामनिवासनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासमाख्याञ्च अङ्गरागस्य चार्पणम् दर्शनं चाप्यगस्त्यस्य धनुषोग्रहणं तथा शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोरुत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापञ्च गृध्रराजनिबर्हणं कबन्धदर्शनं चैव पम्पायाश्चापि दर्शनं शबरीदर्शनं चैव फलमूलाशनं तथा प्रलापं चैव पम्पायां हनूमद्दर्शनं तथा ऋष्यमूकस्य गमनं सुग्रीवेण समागमं प्रत्ययोत्पादनं सख्यं वालिसुग्रीवविग्रहं वालिप्रमथनं चैव सुग्रीवप्रतिपादनं ताराविलापं समयं वर्षरात्रनिवासनं कोपं राघवसिंहस्य बलानामुपसङ्ग्रहं दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च ऋक्षस्य बिलदर्शनं प्रायोपवेशनं चैव सम्पातेश्चापि दर्शनं पर्वतारोहणं चैव सागरस्यापि लङ्घनं समुद्रवचनाच्चैव मैनाकस्य च दर्शनं राक्षसीतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायाश्च निधनं लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्यापि विचिन्तनम् आपानभूमिगमनमवरोधस्य दर्शनं दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानं सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानं च सीतायाश्चापि भाषणम् राक्षसीतर्जनं चैव
त्रिजटास्वप्नदर्शनम् मणिप्रदानं सीताया वृक्षभङ्गं तथैव च राक्षसीविद्रवं चैव किङ्कराणान्निबर्हणम् ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनं प्रतिप्लवनमेवाथ मधूनां हरणं तथा राघवाश्वासनं चैव मणिनिर्यातनं तथा सङ्गमं च समुद्रेण नलसेतोश्च बन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनं विभीषणेन संसर्गं वधोपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणं रावणस्य विनाशं च सीतावाप्तिमरेः पुरे विभीषणाभिषेकं च पुष्पकस्य च दर्शनम् अयोध्यायाश्च गमनं भरद्वाजसमागमं प्रेषणं वायुपुत्रस्य भरतेन समागमं रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनं स्वराष्ट्ररञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चिद् रामस्य वसुधातले तच्चकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे काव्यसङ्क्षेपः नाम तृतीयः सर्गः।